महाप्राणदीपं शिवं शिवं महुंकाररूपं शिवं शिवं महसूर्यचन्द्रात्रिनेत्रं पवित्रं महगाढतिमिरान्तकं सौरगात्रं महकान्तिबीजं महदिव्यतेजं भवानी समेतं भजे मञ्जुनाथम्। ॐ नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च भवहराय च महाप्राणदीपं शिवं शिवं भजे मञ्जुनाथं शिवं शिवम् अद्वैतभास्करम् अर्धनारीश्वरं मृदुसहृदयसङ्गमं चतुर्दधिसङ्गमं पञ्चभूतात्मकं षट्शत्रुनाशकं सप्तस्वरेश्वरम् अष्टसिद्धीश्वरं नवरसमनोहरं दशदिशासु विमलम् एकादशोज्ज्वलम् एकनाथेश्वरं प्रस्तुतिवशङ्करं प्रथमघनकिङ्करं दुर्जनभयङ्करं सज्जनशुभङ्करं प्राणिभवतारकं प्रकृतिहितकारकं भुवनभव्यभवनायकं भाग्यात्मकं रक्षकम् ईशं सुरेशं वृषेशं परेशं नटेशं गौरीशं गणेशं भूतेशं महामधुरपञ्चाक्षरी मन्त्रमाद्यं महहर्षवर्षप्रवर्षं सुधीशं नमो हराय च स्वरहराय च पुरहराय च रुद्राय च भद्राय च इन्द्राय च नित्याय च निर्धित्याय च महाप्राणदीपं शिवं शिवं भजे मञ्जुनाथं शिवं शिवं ढं ढं डडं ढं डडं ढं डडं डं डडङ्कानिनादनवताण्डवाडम्बरं तद्धिम्मि तकधिम्मि धिद्धिम्मि दिद्धिम्मि सङ्गीतसायि सुमकमलभम्भरम् ओंकार ह्रीङ्कार श्रीङ्कार हैङ्कार मन्त्रबीजाक्षरं मञ्जुनाथेश्वरं ऋग्वेदमाद्यं यजुर्वेदवेद्यं सामप्रगीतम् अथर्वप्रभातं पुराणेतिहासं प्रसिद्धं